इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। एशियायाः बृहत्तमो विमान प्रदर्शन कार्यक्रमो अद्य बेंगलुरु नगरे प्रारभते। विपक्षिदलैः कृषि विधेयकमालक्ष्य कृत कोलाहल कारणात् ह्यः उभयोः सदनयोः कार्यं नैकवारं स्थगितम्। केन्द्रीय शिक्षा मन्त्री रमेश पोखरियाल निशंकः सीबीएसई बोर्ड परीक्षाणां तिथि सारिणीं ह्यः उद्घोषितवान्। निवेशकैः भूयोऽपि उद्योगपतिभिः अर्थशास्त्रिभिश्च सत्रस्य अस्य वित्त संकल्पना पत्रं दूरदर्शी भारतोन्नयन दिशि प्रभावोत्पादकं च प्रतिपादितम्। अपि च देशे साम्प्रतं कोविड महामार्याः स्वास्थ्य प्रतिशतता 97.05 अंकिता। भूयोऽपि 50,000+93,00,000 जनाः सूच्यौषध प्रदानेन लाभान्विताः जाताः। प्रियाः श्रोतारः, कोरोणा महामार्याः प्रतिसंघर्षे देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। एशियायाः बृहत्तमा प्रदर्शनी एरो इंडिया अद्य बेंगलुरु नगरे प्रारभते। रक्षामंत्री राजनाथ सिंहः त्रिदिवसात्मकस्यास्य एरो इंडिया इति प्रदर्शन कार्यक्रमस्य उद्घाटनं विधास्यति। अयं कार्यक्रमः प्रथमवारं कोविड महामारी कारणात् संकरविधया आयोज्यते। एरो इंडिया इति प्रदर्शन कार्यक्रमे प्रतिभागिनः भौतिक रूपेण दृश्य श्रव्य प्रणाल्या च द्विधा द्रष्टुं शक्यन्ते। अयं कार्यक्रमः सर्वथा भारतीय सुरक्षा क्षेत्रे भारतीयं मञ्चं प्रदर्शयितुं आयोज्यते। 200+ सहमति ज्ञापन पत्राणि अस्मिन् कार्यक्रमे स्वीकर्तृ उत्पादक संस्थाभिश्च हस्ताक्षरी करिष्यन्ते। विपक्षिदलै कृषि विधेयकमालक्ष्य कृत कोलाहल कारणात् ह्यः उभयोः सदनयोः कार्यं नैकवारं स्थगितम्। विपक्षिदलानां सदस्याः विधेयकस्योपरि सद्यः चर्चायाः व्याजेन मध्ये सदनं समागत्य कोलाहलं कृतवन्तः। एतदभिलक्ष्य एव सदनस्य ह्यस्तनं कार्यं स्थगितम्। केन्द्रीय शिक्षामन्त्री रमेश पोखरियाल निशंकः सीबीएसई बोर्ड परीक्षाणां सारिणीं ह्यः उद्घोषितवान्। ह्यः उद्घोषित सारण्यनुसारं दशम कक्षायाः बोर्ड परीक्षाः मई मासस्य चतुर्थे दिनांके भाषा परीक्षाभिः सह प्रारप्स्यन्ते। मुख्य विषयाणां परीक्षाः षड्दिनांकतः आंग्लभाषायाः परीक्षया प्रारप्स्यन्ते। अन्तिमा कम्प्यूटर एप्लीकेशन्स इति परीक्षा जून मासस्य 7 दिनांके आयोजयिष्यते। द्वादश कक्षायाः कृतेऽपि परीक्षारम्भः चतुर्थतः आंग्लविषयक परीक्षया भविष्यति तथा चान्तिमा परीक्षा जून मासस्य 11 दिनांके भविष्यति। रक्षामन्त्रिणा राजनाथ सिंहेन ह्यः आत्मनिर्भर भारत कार्यक्रमं सम्बोधयता रक्षा उपकरणानां उत्पादने बलं प्रदत्तम्। देशे साम्प्रतं कोविड महामार्याः स्वस्थता प्रतिशतता 97.05 अंकिता। विगतासु चतुर्विंशति होरासु 23,400+ रोगिणः स्वस्थीभूताः। सर्वकारेण प्रतिपादितं यद् भूयोऽपि 50,000+93,00,000 जनाः सूच्यौषध प्रदानेन लाभान्विताः जाताः। केन्द्रीय स्वास्थ्य मन्त्रिणा निगदितं यत् विगते अहोरात्रे प्रायशः 91,000+ स्वास्थ्यकर्मिणः सूच्यौषधेन लाभान्विताः सञ्जाताः। अमेरिकायाः राष्ट्रपतिना जो बाइडेन इत्याख्येन म्यांमार इति घटनाक्रमं लोकतन्त्रस्य अस्य अपि च संविधानाश्रित शासनस्योपरि प्रत्यक्षं प्रहारः प्रतिपादितः। निवेशिकैः सत्रस्य अस्य वित्त संकल्पना पत्रं भूयोऽपि प्रशंसितः इति वार्ताः।